ओम नमो भगवते वासुदेवाय। अथ एकादशस्कन्धः प्रथमोऽध्यायः। श्री बादरायणी उवाच। कृत्वा दैत्यवधं कृष्णः सरामो यदुभिर्वृतः भुवोऽवतारयतु भारं जविष्ठं जनयन् कलिं। ये कोपिताः सुबहुपाण्डुसुताः सपत्नैः दुर्द्यूतहेलनकचग्रहणादिभिस्तान् कृत्वा निमित्तमितरेतरतः समेतान् हत्वा नृपान् निरहरत् क्षितिभारमीशः। भूभारराजप्रतनायदुभिर्निरस्य गुप्तैः स्वबाहुभिरचिन्तयदप्रमेयः मन्येऽवनेऽर्ननुगतोऽप्यगतं हि भारं यद्यादवं कुलमहो अविषह्यमास्ते। नैवान्यतः परिभवोऽस्य भवेत् कथञ्चित् मत्संश्रयस्य विभवोन्नहनस्य नित्यम् अन्तः कलिं यदुकुलस्य विधाय वेणुस्तम्भस्य वह्निमिव शान्तिमुपैमि धाम। एवं व्यवसितो राजन् सत्यसङ्कल्प ईश्वरः शापव्याजेन विप्राणां सञ्जह्रे सुकुलं विभुः। स्वमूर्त्या लोकलावण्यनिर्मुक्त्या लोचनं नृणां गीर्भिस्ताः स्मरतां चित्तं पदैस्तानीक्षतां क्रियाः। आच्छिद्य कीर्तिं सुश्लोकां विदत्या ह्यञ्जसा नुकौ तमोनया तरिष्यन्दीत्यगात् स्वं पदमीश्वरः। राजोवाच। ब्रह्मण्यानां वदान्यानां नित्यं वृद्धोपसेविनां विप्रशापः कथमभूद् वृष्णीनां कृष्णचेतसां यन्निमित्तः स वैशापो यादृशो द्विजसत्तम कथमेकात्मनां भेद एतत् सर्वं वदस्व मे। श्रीशुक उवाच। बिभ्रद्वपुः सकलसुन्दरसन्निवेशं कर्माचरन् भुवि सुमङ्गलमाप्तकामः आस्थाय धामरममाण उदारकीर्तिः संहर्तुमैच्छत कुलं स्थितकृत्यशेषः। कर्माणि पुण्यनिवहानि सुमङ्गलानि गायज्जगत्कलिमलापहराणि कृत्वा कालात्मना निवसता यदुदेवगेहे पिण्डारकं समगमन् मुनयो निसृष्टाः। विश्वामित्रोऽसितः कण्वो दुर्वासा भृगुरङ्गिरा कश्यपो वामदेवोऽत्र वसिष्ठो नारदादयः क्रीडन्तस्तानुपव्रज्य कुमारा यदुनन्दनाः उपसङ्गृह्य पप्रच्छुः अविनीता विनीतवत्। ते वेषयित्वा स्त्रीवेषैः साम्बं जाम्बवती सुतम् एषा पृच्छति वो विप्रा अन्तर्वत्न्यसिते क्षणा प्रष्टुं विलज्जती साक्षात् प्रब्रूता मोघदर्शनाः। प्रसोष्यन्ती पुत्रकामा किंसित् सञ्जनयिष्यति एवं प्रलब्धा मुनयः तानूचुः कुपिता नृप जनयिष्यति वो मन्दामुसलं कुलनाशनं। तच्छ्रुत्वा ते अतिसन्त्रस्ता विमुच्य सहसोदरं साम्बस्य ददृशुस्तस्मिन् मुसलं खल्वयस्मयम् किं कृतं मन्दभाग्यैर्न किं वदिष्यन्ति नो जनाः इति विह्वलिता गेहानादाय मुसलं ययुः। तच्चोपनीय सदसि परिम्लानमुखश्रियः राज्ञ आवेदयाञ्चक्रुः सर्वयादवसन्निधौ श्रुत्वा मोघं विप्रशापं दृष्ट्वा च मुसलं नृपा विस्मिता भयसन्त्रस्ता बभूवुर्द्वारकौकसः। तच्चूर्णयित्वा मुसलं यदुराजः स आहुकः समुद्रसलिले प्रास्यल्लोहं चास्यावशेषितं कश्चिन्मत्स्योग्रसिल्लोहं चूर्णानि तरलैस्ततः उह्यमानानि वेलायां लग्नान्यासन् किलैरकाः। मत्स्यो गृहीतो मत्स्यघ्नैः जालेनान्यैः सहार्णवे तस्योदरगतं लोहं सशल्ये लुब्धकोकरोत्। भगवान्यात सर्वार्थ ईश्वरोऽपि तदन्यथा कर्तुं नैच्छद्विप्रशापं कालरूप्यन्वमोदत।
श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे एकादशस्कन्धे प्रथमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।